एनाक्षर क्षमाम्नाय मदगम्यं महेश्वरात् कुरुस्तं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुद्यां विरच्यते। अस्तु अंतिम वर्ग कियत् पर्यन्तम् आगतम् आसीत्? वस्तुतः वयम् अस्माकं प्रकरणस्य अन्तिमभागे स्मः इदानीम्। अहं ह्यः केवलमेव विनोदाय दृष्टवान्। तर्हि सूत्राणि सन्ति इतोपि, तर्हि एतत् प्रकरणं समाप्तं भवति। पञ्चत्रिंशदधिक 100 सूत्राणि सन्ति, 13-14 दिनानां वर्गः भवति सामान्यम्। 13-14 दिनानां वर्गे एतत् समापयितुं शक्नुमः। इत्युक्ते नवम्बर् मासस्य प्रथमसप्ताहे अस्माकं वर्गः समाप्तः भवति। अस्तु, इदानीं 2003 तरप्तमपूगः इति सूत्रम् अभवत्। 2004 किमे तिङ् अव्यय अव्ययघादाम् आमु आमु अद्रव्यप्रकर्षे इति सूत्रम् अभवत्। किमे तिङ् अव्ययघात् आमु अद्रव्यप्रकर्षे, तत्सूत्रमपि समाप्तम्। इदानीम् अग्रिमं सूत्रं द्विवचनविभज्य उपपदे तरबीयसुनौ इति अग्रिमं सूत्रं। द्विवचनविभज्य उपपदे तरबीयसुनौ इति अग्रिमं सूत्रम्। तत्र एवमस्ति, द्वयोः एकस्य अतिशये विभक्तव्ये वस्तु किमपि द्वयं वा व्यक्तिद्वयं वा पदार्थद्वयं वा किमपि वा भवतु, द्वयोः एकस्य अतिशये विभक्तव्ये अर्थात् द्वयोः मध्ये एकस्य किञ्चित् अतिशायकत्वं दर्शयितुम् इच्छति, विभक्तिं विभक्तं कर्तुं विभज्य वक्तुम् इच्छति, तर्हि तत्र सुप्तिङन्तात् एतौ तौ स्तः इति कौ प्रत्ययौ तरप् इयसुन् इति प्रत्ययद्वयं। द्विवचनविभज्य उपपदे इति उक्तमस्ति, द्विवचनविभज्य उपपदे उच्यते अनेन इति वचनम्, उच्यते अनेन इति वचनम्, द्वयोः अर्थयोः वचनं द्विवचनम्, तदेव द्विवचनम् इत्यस्य अर्थः। उच्यते अनेन, उच्यते अनेन इति तत्र अस्ति एतत् सर्वं द्विवचनविषये। पश्यतु, उच्यते अनेन इति वचनम्, तदनन्तरं द्वयोः अर्थयोः वचनं द्विवचनं, द्व्यर्थप्रतिपादकम् इति यावत्। अत्र द्विवचनम् इति संज्ञाविषयः नास्ति, तदेव अत्र तद् महत्वपूर्णम्। अत्र द्विवचनम् इति शब्देन यदा अस्माकं प्रसिद्धं विभजन द्विवचनम् इति न स्वीकर्तव्यम्। यदा वयम् एकवचनं द्विवचनं बहुवचनम् इति वदामः, तद् द्विवचनं नास्ति। अत्र वचनम् इत्यस्य उच्यते अनेन इति वचनं, द्वयोः अर्थयोः वचनम् अर्थात् द्वयोः पदार्थयोः वचनं द्विवचनम् अर्थात् द्व्यर्थप्रतिपादकम् इति अर्थः। न द्विवचनसंज्ञकमिह गृह्यते व्याख्यानात्। विभक्तव्यम् इति सूत्रे अस्ति, विभज्य सूत्रार्थे तत्र विभक्तव्ये इति सूत्रार्थे अस्ति, तस्य अर्थः विभक्तव्यशब्दस्य अर्थः विभज्यम् इति अर्थः, विभज्ये इति। तत्र द्विवचनं च विभज्यं चेति समाहारद्वन्द्वः, द्विवचनविभज्यं च इति। तत्र द्विवचनं च विभज्यं च इति समाहारद्वन्द्वः,
अनन्तरं द्विवचन विभज्यं च तदुपपदं च इति कर्मधारयः अर्थात् द्व्यर्थ प्रतिपादके विभक्त विषयके च उपपते सति इति अर्थः द्व्यर्थ प्रतिपादके विभक्तव्य विषये विभज्य इति उपपदं सति इति फलितम् प्रातिपदिकादिति तिङ् इति च अनुवर्तते प्रातिपदिकादिति अनुवर्तते तिङ् इति च अनुवर्तते अतिशयने इति अनुवर्तते अतिशयने इति अनुवर्तते तर्हि एतावद् तावदेव तत्र मनोरमातः द्रष्टव्यमस्ति अन्य किञ्चित् अधिकं विवरणमस्ति तदिदानीं वयं त्यजामः पूर्णं तु आवश्यकता इदानीम् अस्माकं नास्ति तत्र द्वयोः अर्थात् वस्तुद्वयं पदार्थद्वयं द्वयोः एकस्य अतिशये विभक्तव्ये एकस्य अतिशयम् अतिशयं स्वीकृत्य विभज्य वक्तव्यं चेत् उपपदे सुप्तिङन्तादौ सुप्तिङन्तात् एतौ स्तः एतौ स्तः इत्युक्ते तरप्रत्ययः अपि भवितुमर्हति इयसुन् प्रत्ययः अपि भवितुमर्हति पूर्वयोः अपवादः पूर्वयोः अपवादः इत्यस्य तत्र पूर्वयोः अपवादः इति पूर्वं विधायकं तत् तमप् इत्यादिकम् उक्तमासीत् खलु तस्य तत्र किमस्ति तस्य अपवाद सूत्रमस्ति एतत् इत्यर्थः पूर्वोक्तप्रत्ययानां तत्र तमप् अनन्तरम् इष्ठन् इति प्रत्ययद्वयम् उक्तमासीत् तमप् तथा इष्ठन् इति प्रत्ययद्वयम् उक्तमासीत् त अतिशायने तमभिष्ठनौ इति तस्य अपवादः एषः तस्य अपवादः अस्ति एषः इति अस्माभिः ज्ञातव्यम् इत्यर्थः पश्यतु अयम् अनयोः अतिशयेन लघुः इति अर्थः तस्मिन् अर्थे अयम् अनयोः तत्र द्वौ स्तः द्वौ पदार्थौ यत्किमपि वा भवतु अयं तर्हि एकम् उद्दिश्य वदति अयम् अतिशयेन लघुः अर्थात् इत्यर्थे लघुतरः इति शब्दः अर्थात् वस्तुद्वयम् तत्र एकवस्तु अपरवस्तु अपेक्षया लघु अस्ति तर्हि तस्य विशेषणमस्ति लघुतरः इति वस्तुद्वयं यस्य अधिकं लघुः अस्ति सः अतिशयेन इति लघुः इत्युच्यते तर्हि लघुतरः इति प्रयोगः भवति तत्र तर्हि लघुतरः इत्यस्य अतिशयेन अयम् अनयोः विग्रहवाक्यं तत्रैव दत्तमस्ति अयम् अनयोः अतिशयेन लघुः इत्यर्थे लघुतरः इति प्रयोगः भवति लघुतरः लघुतरः इति प्रयोगः कथं भवति लघुतरः इति रूपसिद्धिः सरलमस्ति लघु इति शब्दः लघुशब्दात् तरप् प्रत्ययः अनेन सूत्रेण द्विवचनविभज्योपपते तरपीयसुनौ इति तत्र विभक्तव्यविषयः तत्र तदेव वस्तुतः तत्र उपपदमस्ति लघु इति उपपदमस्ति लघु इति तत्र विभजनस्य आधारः उपपदं तर्हि लघुः प्लस् तरप् लघुतर उपकारस्य संज्ञालोपः भवति तरशब्दः लघुतर इति भवति लघुतरशब्दात् सुप्रत्ययरूपे विसर्गे लघुतरः इति रूपं भवति तदनन्तरं लघीयान् इत्यपि भवति लघीयान् इत्यपि भवति लघीयान् इत्यत्र किं भवति लघीयान् इत्यत्र इयसुन् प्रत्ययः भवति इयसुन् प्रत्ययः लघीयान् इयसुन् प्रत्यये लघु इयस् इति अवशिष्यते इयसुन् मध्ये नकारस्य संज्ञालोपः उकारस्य संज्ञालोपः
तरही लघु यस, लघु यस यस तत्र टिलोपः भवति। नकारः इति भवति, उकारः इति भवति, तत्र टिलोपे लघु लघ यस लखीयस इति भवति, लखीयस लखीयस इति भवति, लखीयस इति प्रातिपदिकम्, लखीयस इति प्रातिपदिकम्। तत्र प्रथम एकवचने तत्र उगिदं दत्त्वाद् नुमागमः भवति, तदनन्तरात् शान्तमहता इति सूत्रेण दीर्घः भवति, एवं लखीयान् इति रूपं भवति, सकारान्तरूपमस्ति खलु, तर्हि तत्र द्रष्टुं शक्नुवन्ति भवन्तः। लखीयान् इति रूपं भवति तत्र प्रथम एकवचने। तत्र विभज्य इति उक्तं खलु सूत्रे, तत्र तत्र द्वयोः एकस्य अतिशये इति उक्तं, तस्य उदाहरणम् एतदस्ति। इदानीं विभज्य वक्तव्यमस्ति, विभक्तव्ये च इति उक्तं खलु, अर्थद्वयं तत्र उक्तमस्ति, द्वयोः एकस्य अतिशये इति एकम् उदाहरणम् इदानीम् उक्तम्। द्वितीयः विषयः विभक्तव्ये, विभक्तव्ये इत्युक्ते विभज्य वक्तव्ये इति, तत्र पश्यतु तस्य उदाहरणं, तत्र विभज्यनं करोति, उदीच्याः प्राच्येभ्यः पटुतराः, उदीच्याः उत्तरदेशस्य जनाः प्राच्यदेशस्य जनेभ्यः इति, प्राच्य प्राच्य इति पूर्वदेशः, तद् उत्तरपूर्व इति तत्र विभजनं करोति, उत्तरपूर्वयोः विभजनं कृत्वा तत्र अतिशयत्वं विभजनं दर्शयति। उदीच्याः, उदीच्याः इति उदीच उत्तरदेशस्य जनाः प्राच्येभ्यः, प्राच्यदेशस्य जनेभ्यः पटुतराः इति प्रयोगः, पटुतराः, पटुतराः इति प्रयोगः कृतः तत्र, चतुराः इत्यर्थः, पटुतराः इत्युक्ते चतुराः इत्यर्थः, अधिकम् अत्यधिकं चतुराः इत्यर्थः, अधिकं चतुराः, उभौ अपि चतुरौ, उभौ अपि चतुरौ, परन्तु उदीच्याः किमस्ति, अधिकं पटुतराः इति, तेषाम् अधिकं चातुर्यम् अस्ति इत्यर्थः, तर्हि पटुतराः इति प्रयोगः, अथवा पटीयांसः इति प्रयोगः, इयसुन् भवति चेत् पटीयांसः, तरप् भवति चेत् पटु, पटु प्लस् तर, पटुतर, तावदेव वक्तव्यमस्ति। अन्यरूपं पटु इयसुन् तत्रापि एवमेव भवति, पूर्व प्रकारेण पटु इयसुन् टित् तत्र एतत् सर्वं स्पष्टम्। प्राच्येभ्यः, प्राच्येभ्यः इति पञ्चमी अस्ति तत्र, प्राच्येभ्यः इति पञ्चमी, पञ्चमी विभक्तेः इति तत्र कारकप्रकरणे एकं सूत्रमस्ति, तस्य आधारेण तद् भवति। अस्तु अग्रे गच्छामः, तावदेव तत्र वक्तव्यम् अस्ति। अजादी गुणवचनादेव इति अग्रिमं सूत्रम्, अजाति गुणवचनादेव, अजाति गुणवचनादेव इति अग्रिमं सूत्रम्।
तद्विदाः न्याप्रातिपदिकात् इत्यादि यथा पूर्वम् अनुवर्तते। नियमसूत्रमस्ति एतत्, नियमसूत्रमस्ति। इष्टन् अनन्तरम् इयसन् इति प्रत्ययद्वयं यदि भवति तत् गुणवचनादेव स्तः इति, गुणवचनादेव भवति इति। अजादि इत्युक्ते अजादिप्रत्ययः, अत्र अस्मिन् प्रकरणे अजादिप्रत्ययः, आहत्य चत्वारः प्रत्ययः, तरप्तमपौ इष्टन् यसुनौ इति चत्वारः प्रत्ययाः अनुक्रान्ताः, तेषां मध्ये यौ अजाति इत्यर्थः। ज्ञातं खलु, तरप्तमभु इष्टनीय इयस् आहत्य चत्वारः प्रत्ययाः प्रतिपादिताः, तरप्तमभु इष्टनीयसुनौ चेति चत्वारः प्रत्ययाः अनुक्रान्ताः, तेषां मध्ये यौ अजाति तौ इत्यर्थः। इत्युक्ते इष्टनीयसुनौ अजाति प्रत्ययौ द्वौ, अन्य तरप अजादिना तमप अजादिना, अजाति प्रत्ययौ कौ, इष्टन् प्रत्ययः इयसुन् प्रत्ययः उभौ अपि अजाति अस्ति, अस्वरेण आरम्भः भवति। तेन कारणेन विवरणे इष्टन्नीयसुनौ इति दत्तम्। सूत्रे अजाति इति उक्तं, सूत्रे अजाति इत्युक्तं, विवरणे इष्टन्नीयसुनौ इति उक्तम्। इष्टन्नीयसुनौ कथं प्राप्तम् इति विवरणं मया कृतम् इदानीं। तरप्तमौ इष्टन्नीयसुनौ चेति चत्वारः प्रत्ययाः अनुक्रान्ताः, तेषां मध्ये यौ अजाति तर्हि इष्टन्नीयसुनौ कुतः भवति? केवलं गुणवचनादेव भवति, अन्यपदार्थविशेषेभ्यः न भवति, केवलं गुणवाचकशब्दाः भवन्ति, ततः भवन्ति इत्यर्थः। तत्र पश्यतु, इष्टन्नीयसुनौ गुणवचनादेव स्तः इति उक्तं तत्र। उदाहरणं, प्रतिष्ठः प्रधियान् इति भवति, प्रतिष्ठः प्रधियान् इति रूपद्वयम्। प्रतिष्ठः प्रधियान्, तत्र प्रथु इति शब्दः, प्रथु इति शब्दः, प्रथुशब्दात् तत्र किं भवति, तरप् इष्टन् प्रत्ययः भवति। प्रथुशब्दात् इष्टन् प्रत्यये अथवा इयसुन् प्रत्ययः, इष्टन् प्रत्ययः भवति चेत् प्रतिष्ठः इति रूपं भवति। प्रथु शब्दात् इष्टन् नकारस्य लोपः इष्ट, प्रथुशब्दस्य ऋकारस्य स्थाने रेफादेशः भवति, ऋतो हलादेर्लघोः इति एकं सूत्रमस्ति षष्ठाध्याये, ऋतोः हलादेर्लघोः इति सूत्रं, तेन सूत्रेण तत्र रेफादेशः भवति, अनन्तरं टिलोपः भवति, तर्हि प्रथ इष्ठ प्रतिष्ठ इति रूपं भवति। एवमेव प्रथियान् इति रूपं भवति, तत्रापि एवं प्रकारस्य ऋकारस्य रेफादेशः भवति, प्र इति प्राभवति। अत्र विषयः प्रथु इति विशालम्, अतिशयेन विशालः इत्यर्थे प्रथु इति भवति। प्रथु इति गुणवाचकः शब्दः, प्रथु इति गुणवाचकः शब्दः। प्रत्युदाहरणमपि दर्शयति, प्रत्युदाहरणमपि दर्शयति। न इह कुत्र, पाचकतरः, पाचकतरः इति वस्तुतः व्यक्तिविशेषः, गुणः नास्ति। पाचकतरः इत्यत्र व्यक्ति अस्ति, गुणः नास्ति।
तेन कारणेन तत्र किं नास्ति इष्ठन् इयसुन् प्रत्ययः प्रत्ययो नस्तः प्रत्युदाहरणमस्ति पाचकतरः पाचकतमः द्वयोः मध्ये अतिशयः इत्यर्थे अयम् अनयोः अतिशयेन पाचकः इति पाचकतरः द्वौ मध्ये बहूनां मध्ये पाचकतमः इति रूपं तस्मात् इष्टनीयसु न भवति कारणं तत्र वस्तुतः गुणवाचकत्वं नास्ति इत्यर्थः अग्रिमं सूत्रं तुः छन्दसि तुः छन्दसि इति अग्रिमं तु त्र त्र इत्यस्य पंचमी एकवचनमस्ति तुः इति सूत्रे सूत्रे तुः इत्युक्ते त्र इत्यस्य पंचमी एकवचनम् त्र अन्तात् इत्यर्थः त्र पंचमी एकवचनम् तुः त्र इति शब्दः त्र इत्यस्य पंचमी एकवचनम् तुः इत्युक्ते त्र अन्त शब्देभ्यः इति त्र इति त्रिन्न त्रिच् त्रिन्नन्ताद् त्रिजन्ताद् तदेव तुः इति तस्य विवरणमस्ति तुः इत्यस्य विवरणमस्ति त्रिन् त्रिच् इति त्र इत्यनेन त्रिन् त्रिचोः सामान्येन ग्रहणम् एव त्रिन् त्रिच् त्र इति शब्देन कस्य ग्रहणं करणीयम् त्रिन् प्रत्ययस्य ग्रहणं करणीयं त्रिच् प्रत्ययस्य ग्रहणं करणीयम् इत्यर्थः अजाति इति अनुवर्तते तर्हि त्रिन्नन्तात् त्रिचन्तात् इष्ठन् इयसुनौ स्तः छन्दसि छन्दसि छन्दो विषयः एषः तर्हि एवं वेदविषये छन्दसि इत्युक्ते वेदविषये छन्दसि वेदविषये त्रिन्नन्तात् त्रिचन्तादृश प्रातिपदिकात् अजादिप्रत्यय अजादिप्रत्ययो भवतः कौ अजादिप्रत्ययो अत्र सन्दर्भानुसारम् अजादिप्रत्ययो इत्युक्ते इष्ठन् इयसुन् प्रत्ययो स्तः इति अस्माभिः स्वीकर्तव्यम् इष्ठन् इयसुन् इति तदेव सूत्रार्थे कथमस्ति त्रिन् त्रिचन्तात् वेदे छन्दसि वेदविषये इष्ठन् इयसुन् प्रत्ययो स्तः इति सूत्रार्थः सन्दर्भानुसारं प्रासङ्गिकं सूत्रमस्ति तुः इष्ठेमेयस्सु इति तुरिष्ठेमेयस्सु इति अग्रिमं सूत्रम् तुरिष्ठेमेयस्सु प्रासङ्गिकं सूत्रं षष्ठाध्यायस्य सूत्रमस्ति षष्ठाध्यायस्य सूत्रमस्ति प्रासङ्गिकं सूत्रमस्ति तदपि कृत्वा कारणम् अत्र प्रक्रियानिमित्तं तस्य सूत्रस्य अपेक्षा अस्ति तदपि कृत्वा अग्रे गच्छामः तुरिष्ठेमेयस्सु इति तुः तुः इष्ठेमेयस्सु इति द्विपदं सूत्रम् तुः इष्ठेमेयस्सु इति द्विपदं सूत्रम् तत्र त्र तुः इत्युक्ते अत्रापि एवमेव समानमेव अर्थः स्वीकरणीयः अत्र न समानं न अत्र पञ्चमेन षष्ठी अर्थः स्वीकरणीयः त्र इत्यस्य तुः इति षष्ठी एकवचनम् त्रिशब्दस्य तत्र किं भवति अनेन सूत्रेण अत्र किञ्चित् अनुवृत्तिः अस्ति लोपः इति अनुवर्तते भस्य अङ्कस्य इति वर्तते षष्ठाध्यायस्य विषयः तेन कारणेन अनुवृत्तौ भिन्नता भवति लोपः भस्य अङ्कस्य इति अनुवर्तते तत्र सूत्रार्थं पश्यामः त्रिशब्दस्य
लोपः स्यात् एषु परेषु इति एषु परेषु इति कस्य कस्य कस्मिन् किं किं परे अस्ति तत्र इत्यपि द्रष्टव्यम् अस्ति इष्ठन् इमन् इयस् इति प्रत्ययत्रयम् एषु इत्युक्ते एषु परेषु इत्युक्ते इष्ठन् इमन् इमनिच् इमन् इयस् तदेव इष्ठमेयस्सु इति उक्तम् इष्ठमेयस्सु इत्युक्ते इष्ठन् इमन् इयस् इष्ठ इम इयसु इति इष्टे इष्ठेमेयस्सु इति इष्ठन् इमन् इयस् तत्र किं भवति तत्र तृ इत्यस्य लोपः भवति तृशब्दस्य लोपः स्यात् एतेषु परेषु इति सूत्रार्थः अस्तु नाम प्रक्रियायां पश्यामः अतिशयेन कर्ता अतिशयेन कर्ता इत्यर्थे अतिशयेन कर्ता इत्यर्थे कथं भवति येषु अतिशयेन कर्ता इत्यर्थे कर्तृशब्दात् इष्ठप्रत्ययः इष्ठन् इष्ठन् इति प्रत्ययः कर्तृशब्दः कर्तृशब्दात् इष्ठन् इति प्रत्ययः तत्र टिलोपः भवितुम् अर्हति परन्तु तदा पूर्वं तृ तस्य लोपः भवति तृ इत्यस्य लोपः भवति कर्तृ इति अस्ति कर्तृ इष्ठ इति अस्ति कर्तृ इष्ठ इत्यत्र तृप्रत्ययस्य लोपः भवति चेत् कर् इति भवति तृप्रत्ययस्य लोपः कर्तृ अस्ति कर् इति भवति कर् इष्ठ कृ कृ भवति खलु कर्तृ तृप्रत्ययः भवति इति कृत्वा तत्र गुणः जातः अन्यथा तृ गच्छति चेत् कृ भवति कृ कृ इष्ठ कृ इष्ठ इति भवति चेत् तस्य पुनः गुणः भवति करिष्ठः अस्तु नाम करिष्ठः इति गुणः तु अस्ति एव कृ इष्ठ इति भवति चेदपि गुणः भवति कर् इष्ठ इति करिष्ठ इति भवति कर् इष्ठ करिष्ठ इति प्रथमम् उदाहरणम् द्वितीयम् उदाहरणम् इयसुन् प्रत्ययस्य दोहीयसि धेनुः इति प्रयोगः अनयोः अतिशयेन दोग्ध्री इत्यर्थः अधिकं दुग्धं ददाति द्वौ द्वयोः मध्ये अधिकं दुग्धं ददाति इत्यर्थे दोहीयसि इति शब्दः दोहीयसि दोहीयसि इति शब्दः तत्र कथं भवति दोग्ध्री इति शब्दः दोग्ध्री इति शब्दः त्रिचन्तशब्दः इयस् दोग्ध्र दोग्ध्र इयस् पुंवद्भावः भवति निपप्रत्ययः अपि गच्छति भस्याढे तद्धिते इति एकं सूत्रमस्ति भस्याढे तद्धिते एतत् सूत्रम् अस्माभिः वार्तिकमस्ति पठितमस्ति अस्माभिः भस्याढे तद्धिते इति वार्तिकम् पूर्वम् अस्माभिः पठितमस्ति तेन वार्तेन किं भवति पुंवद्भावः भवति
दोग्ध्री इत्यस्य नीपवृत्ते से निवृत्तिरपि भवति तर्हि अवशिष्यते तत्र दोग्ध्रियस् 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 इति स्थिते त्र इत्यस्य लोपः भवति दोग्ध्र इति शब्दः त्रिचन्द शब्दः तर्हि त्र गच्छति चेत् तत्र हकारस्य स्थाने तत्र वस्तुतः खकारः दृश्यते दोघ तत्र वस्तुतः दोघ्री इति एतत् सर्वं त्र आधारितम् अस्ति त्र निवृत्तौ एतत् सर्वं निवर्तते तर्हि दुह इति भवति दुह लोपः भवति चेतपि दुह इयस् दुह इयस् दुहीयस् उगिदश्च इति सूत्रेण तत्र ङीप् तर्हि दुहीयसि इति भवति त्र आधारितगुणः अस्ति सार्वधातुकप्रत्ययः सार्वधातुकप्रत्ययः इति सूत्रेण तत्र सार्वधातुकप्रत्ययः अस्ति इति कृत्वा दुह तस्य गुणः भवति सर्वधातुक अर्थधातुकयोः इति गुणः यदा करिष्ठः इत्यत्र वयं कृतवन्तः कृ इति अभवत् इति उक्तं कृ इष्ठ किमर्थं प्रत्ययलोपे प्रत्ययलक्षणम् इति अस्ति तृ इत्यस्य लोपः जातः तथापि प्रत्ययलोपे प्रत्ययलक्षणम् आश्रित्य तत् किं भवति तत्र सार्वधातुक अर्थधातुकयोः इति तत्र गुणः भवति गुणः भोज्य दुह इति दोह भवति कृ इति करि भवति एवं करिष्ठः दोहीयसि इति रूपद्वयम् अतिशयेन कर्ता इति करिष्ठः अतिशयेन दोग्ध्री इति दोहीयसि इति रूपद्वयम् स्पष्टमस्ति चेत् अग्रे गन्तुं शक्नुमः वयम् अग्रिमं सूत्रं प्रशस्यस्य श्रः इति अग्रिमं सूत्रम् प्रशस्यस्य श्रः तत्र अजादौ इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रकृतम् अनुसरामः पञ्चमाध्यायस्य तृतीयपादस्य षष्ठीतमं सूत्रम् प्रशस्यस्य श्रः इति सूत्रम् तत्र प्रशस्यस्य इत्युक्ते कः अर्थः प्रशस्य शब्दः प्रशस्य इति शब्दस्य स्थाने श्र इति आदेशः भवति अजातिप्रत्यये परे अस्य श्र आदेशः स्यात् अजाद्योः इति सूत्रार्थः अस्य इत्युक्ते प्रशस्य इत्यस्य श्र इति आदेशः स्यात् अजाद्योः अजाद्योः इत्युक्ते अजातिप्रत्यये परे अजातिप्रत्ययः इति सन्दर्भः प्रकरणानुसारम् अजातिप्रत्ययः इत्युक्ते इष्ठन् इयसुन् इति प्रत्ययद्वयम् इष्ठन् इयसुन् इति प्रत्ययद्वयम् इष्ठन् इयसुन् इति प्रत्ययद्वये परे प्रशस्य इत्यस्य स्थाने श्र इति आदेशः भवति इत्यर्थः अस्य श्र आदेशः स्यात् अजाद्योः प्रक्रियापूर्णं कर्तुं प्रक्रियायाः पूर्णतायै प्रासङ्गिकम् एकं सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य प्रकृत्यैकाच् इति सूत्रम् प्रकृत्यैकाच् इति सूत्रम्
षष्ठाध्यायस्य सूत्रमस्ति प्रकृत्या एकाच् इति सूत्रस्य पदच्छेदः इष्टमेयस्सु इति अनुवर्तते भस्य अंगस्य इति अधिकारद्वयम् इष्टमेयस्सु इति अनुवर्तते भस्य अंगस्य इति तत्र अधिकार इष्टादिषु एकाच् प्रकृत्या स्यात् इति उक्तम् तत्र किं भवितुम् अर्हति स्म प्रशस्य इति शब्दः सूत्रार्थं वदामि ततः पूर्वं सन्दर्भं दर्शयामि तत्र श्रेये प्रशस्य इति शब्दात् प्रशंसनि अयम् एषाम् अतिशयेन प्रशस्यः इति विग्रहे अयम् एषाम् अतिशयेन प्रशस्यः तत्र अस्ति तत्र प्रशस्य शब्दात् इष्टन् प्रत्ययः भवति प्रशस्य शब्दस्य स्थाने श्र इति आदेशः भवति तर्हि श्र इष्ठ भवति तत्र टेः इति सूत्रेण तत्र श्रेः इति सूत्रेण श्र इत्यस्य टि लोपः भवितुम् अर्हति टि लोपप्राप्तिः भवितुम् अस्ति टेः इति सूत्रेण टि लोपप्राप्तिः भवति तस्य निषेधार्थम् इदं सूत्रम् प्रकृत्ये आच् इति अत्र किं भवति इष्टादिषु एकाच् प्रातिपदिकं तत्र किं भवति तस्य एकाच् अस्ति चेत् प्रकृत्या स्यात् इति लोपः न भवति पूर्ववत् भवति प्रकृति यथा अस्ति तथैव तिष्ठति अत्र शरा इति एकाच् अस्ति शरा इति प्रातिपदिके केवलम् एकः एव अच्छस्ति स्वरः अ तेन कारणेन तद् एकाचस्ति एकाचस्ति इति कृत्वा तत्र किं न भवति एकाचस्ति इति कृत्वा तत्र टिलोपः न भवति तत्र टिलोपः न भवति इति एतस्य सूत्रस्य आशयः एतस्य सूत्रस्य कः आशयः इदानीं स्पष्टम् अर्थात् तत्र अल्लोपो अनः नस्तद्धिते यस्येति च टेः इत्यादेः एतत् प्रकरणस्थलोपस्य स्थलोपस्य अयं प्रकृतिभावः इति भाष्ये स्पष्टं तत् केवलम् एकस्य सूत्रस्य नास्ति तत्र मनोरमायां ततोपि विवरणमस्ति पश्यतु अल्लोपोऽनः नस्तद्धिते यस्येति च टेः इत्यादेः एतत् प्रकरणस्थलोपस्य अयं प्रकृतिभावः इति अल्लो केवलम् एकस्य सूत्रस्य टिलोपस्य निषेधः नास्ति अल्लोपोनः इति सूत्रेण भवति तत्रापि अस्ति नस्तद्धिदेशेपि यस्येति च इति लोपेऽपि टेः इत्यादेः एतत् प्रकरणस्थलोपस्य अयं प्रकृतिभावः इति भाष्ये स्पष्टम् इति तद्वाक्यं स्मर्तव्यम् तदनन्तरम् इदानीं प्रक्रियां पश्यामि तर्हि श्र इति अभवत् इष्टम् इति अभवत् श्र इष्टम् इति स्थिते इदानीं किं भवति गुणः भवति कारणं प्रकृतिभावः अकारस्य लोपः न भवति श्र तर्हि श्र अकारः इष्ठ द्वयोर्मध्ये अकार इकारयोर्मध्ये गुणः गुणे श्रेष्ठ इति रूपं भवति तर्हि श्रेष्ठशब्दस्य व्युत्पत्ति एवं भवति श्रेष्ठम् इति वयं वदामः तर्हि तस्य व्युत्पत्ति एवं भवति प्रशस्य इति शब्दः प्रशस्य शब्दात् तस्य श्र इति आदेशः भूत्वा श्रेष्ठ इति शब्दः भवति एवं
इयसुन् प्रत्ययः भवति चेत् श्रेयान् इति रूपं भवति प्रशस्य इयस् प्रशस्य इयस् प्रशस्य इत्यस्य स्थाने श्र इति आदेशः श्र इति आदेशः श्र इयस् अस्तु श्रायस् श्रेयस् प्रथम एकवचने श्रेयान् प्रथम एकवचने श्रेयान् इति भवति अग्रिमं सूत्रं ज्या च प्रशस्यस्य ज्या आदेशः स्यात् इष्ठेयसोः इति तत्र किञ्चित् विशिष्टं ज्ञप्तप्रथमात् प्रशस्यस्य इति अनुवर्तते अजादी इति अनुवर्तते तद्धिताः वयं जानीमः ज्येष्ठः इति शब्दः तस्य व्युत्पत्तिं दर्शयति ज्येष्ठः इति शब्दस्य व्युत्पत्तिं दर्शयति प्रशस्यस्य अजादी इति च अनुवर्तते एवं प्रशस्य शब्दस्य स्थाने ज आदेशः स्यात् किं परे इष्ठन् तत्सर्वमस्ति इष्ठेयसोः इष्ठन् और इयस् इयसु इष्ठन् इयसुन् इति प्रत्ययोः परे प्रशस्यस्य ज्या आदेशः अपि भवति ज्या आदेशः प्रशस्यस्य अपरः आदेशः प्रशस्यस्य श्रः इति तु आगतमस्ति अजादिप्रत्यये परे प्रशस्यस्य स्थाने ज्या आदेशः अपि भवति तस्य उदाहरणं ज्येष्ठः इति उदाहरणम् इष्ठन् प्रत्ययस्य इयसुन् प्रत्ययस्य ज्यायान् इति उदाहरणं तदग्रिमसूत्रोत्तरं वदति ज्या ज्येष्ठः तत्र स्पष्टमस्ति किमपि विशेषतः नास्ति प्रशस्य इष्ठन् प्रशंसनीयः इत्यर्थे अयम् एषाम् अतिशयेन प्रशस्यः इत्यर्थे ज्येष्ठः इति प्रशस्य शब्दात् ज आदेशः ज इष्ठ तत्र गुणः पूर्ववत् टिलोपः तस्य निषेधः एतत्सर्वं भवति ज इष्ठ ज्येष्ठ इति भवति गुणः ज्येष्ठः इति सुप्रत्ययऋतुविसर्गे ज्येष्ठः ज्यायान् इत्यत्र प्रासङ्गिकं सूत्रमेकमस्ति ज्यादादीयसः इति ज्यादादीयसः इति जातादीयसः इति सूत्रं प्रकरणवशाद् आगतं प्रसङ्गवशाद् आगतं तत्र षष्ठाध्यायस्य चतुर्थपादस्य 160 षष्ट्यधिक एकशतं ज्यात् आत् इयसः
इति पदच्छेदः ज्यात् आत् इति पदच्छेदः ज्यातात् ज्यातात् इयसः ज्यात् परस्य इयसः आकारः स्यात् इति सूत्रार्थः भाधिकारे अंगाधिकारे अस्ति तत्र ज्यात् परस्य इयसः आकारः स्यात् इयसः आकारः स्यात् इति उक्तं तर्हि कस्य वर्णस्य आकारः भवति इति परिभाषा आदेः परस्य इति आदेः परस्य इति परिभाषा इष्ठन् तत्र ज्या भवति चेत् तत्र सः आदेः तत्र जा इत्यस्य इयसुन् इत्यस्य जा प्रत्ययात् परस्य इयसुन् इत्यस्य किं भवति आकारः भवति इति उक्तं परन्तु सः आकारः अन्तिमवर्णस्य तु न भवति सामान्यतः तदर्थमेव आदेः परस्य इति सूत्रं तत्र दर्शयति इयसुन् इति तद् दर्शयितुमेव आदेः परस्य इति परिभाषा अन्यथा सामान्यतः अन्तस्य लोपः भवति खलु सर्वदा तर्हि अत्र अन्तस्य नास्ति आदेः परस्य इति तत्र उदाहरणं पश्यामः प्रशस्य इयस् प्रशस्य इत्यस्य स्थाने ज्य इति आदेशः ज्य इयस् तत्र ज्य इति अस्ति तदनन्तरम् इयस् अस्ति ज्य अस्ति तदनन्तरम् इयस् अस्ति तर्हि तत्र किं भवति इयस् इत्यस्य ईकारस्य स्थाने किं भवति आकारादेशः भवति ज्य आयस् इति भवति जादादीयसः इति सूत्रेण जादादीयसः इति सूत्रेण तत्र जादादीयसः इति सूत्रेण तत्र इयसो नित्यस्य ईकारस्य स्थाने आकारादेशः भवति आकारादेशः भवति चेत् ज्या आयस् इति भवति दीर्घसन्धि भवति दीर्घसन्धि भवति ज्यायस् इति भवति प्रथम एकवचने ज्यायान् इति रूपं भवति ज्यायान् इति वृद्धस्य च इति अग्रिमं सूत्रम् वृद्धस्य च वृद्धशब्दस्यापि एवं ज आदेशः ज इति अनुवर्तते अजाति अनुवर्तते यदा अतिशयेन वृद्धः इति दर्शयितुं ज्येष्ठः इति प्रयोगः भवति वयं सामान्यतः व्यवहारे कुर्मः सः वृद्धः इति वयं न वदामः सः ज्येष्ठः इति वयं वदामः ज्येष्ठः इति वदामः तत् कथं वृद्धशब्दादपि ज आदेशः भवति ज आदेशः स्यात् अजात्योः वृद्धस्य वृद्धशब्दात् वृद्धशब्दस्य स्थाने अजातिप्रत्यये परे ज आदेशः स्यात् इति सूत्रार्थः ज आदेशः स्यात् अजात्योः तत्र वृद्धस्य इति वृद्धस्य ज आदेशः वृद्धशब्दस्य ज आदेशः स्यात् अजाद्योः तर्हि तत्र वृद्धः अतिशयेन वृद्धः अतिशयेन वृद्धः इत्यर्थे वृद्धशब्दात्
अनयोः अतिशयेन वृद्धः इत्यर्थे किं भवति? अनयोः अतिशयेन वृद्धः इत्यर्थे ज्यायान् भवति, सामान्यतः अतिशयेन वृद्धः इत्यर्थे ज्येष्ठः भवति। इयसुन् प्रत्ययः द्वयोः मध्ये भवति खलु, अग्रे तत्र ज्येष्ठः अस्तु, तत्र किमपि वक्तव्यं नास्ति, प्रक्रिया तु भवन्तः जानन्ति, कारणं तत्र केवलं वृद्धशब्दस्य स्थाने ज्या करणीयमस्ति, अन्यत् सर्वं समानमस्ति, पूर्वं कृतं तदेव। अन्तिकबाठयोर्नेदसाधौ इति अग्रिमं सूत्रम्। अन्तिकबाठयोः नेदसाधौ, नेद इति आदेशः, साध इति आदेशः, आदेशद्वयम् अनेन विधा, तदेव नेदसाधु इति उक्तम्। नेदसाधु इत्युक्ते नेद इति प्रत्ययः, साध इति प्रत्ययः, कयोः? अन्तिकबाठयोः, अन्तिकबाठयोः, अन्तिकबाठ अनयोः इष्ट इयसुन् परतः, अंतिक शब्दात् नेद, बाठ शब्दात् साथ इति आदेशो स्तः इत्यर्थः, मनोरमायां सूत्रार्थः दत्तः अस्ति। पश्यतु, अंतिक बाठ अनयोः इष्टियसुनोः परतः नेद साध इत्येतौ आदेशौ स्तः इत्यर्थः। अन्तिक बाठ अनयोः इष्टियसुनोः परतः नेद साध इत्येतौ आदेशौ स्तः इत्यर्थः। अन्तिकशब्दात् नेद इति आदेशः भवति, बाठशब्दात् साध इति आदेशः क्रमशः भवति। तत्र एवमस्ति सूत्रार्थः स्पष्टः, उदाहरणं पश्यामः। नेदिष्ठः, नेदीयान् यद् बहु प्रसिद्धाः शब्दाः, नेदिष्ठः नेदीयान् इति, तत्र पश्यतु सर्वेषाम् अतिशयेन अन्तिकः, अत्यन्तं निकटवर्ती इत्यर्थे अन्तिकशब्दात् इष्ठप्रत्ययः, अन्तिकशब्दात् इष्ठप्रत्ययः, अन्तिक इष्ठ, अन्तिकशब्दस्य स्थाने नेद इति आदेशः, अन्त्यवर्णस्य लोपः, अकारस्य लोपः, नेद इष्ठ नेदिष्ठ, अयं मम नेदिष्ठः इत्युक्ते सर्वस्मात् प्रियः एषः, अत्यन्तसमीपवर्ती इत्यर्थः, अयं नेदिष्ठः। एवं द्वयोः मध्ये किं भवति? अनयोः अतिशयेन अन्तिकः इत्यर्थे नेदीयान्, कारणं इयसुन् प्रत्ययः द्वयोः मध्ये भवति, इष्टन् प्रत्ययः बहूनां मध्ये भवति, तन्मनसि स्थापयतु। तर्हि अनयोः अतिशयेन अन्तिकः नेदीयान् इति प्रयोगः, तत्रापि नेदीयश, नेद इयस्, नेदीयस्, नेद इयस्, यस्य इति चेत् अकारलोपः, नेदीयस्, नेदीयान् इति प्रथमा एकवचने। बाढः इति शक्तिशाली इत्यर्थे बाढः इति, सर्वेषाम् अतिशयेन बाठः इत्यर्थे साधिष्ठः इति प्रयोगः, सर्वेषाम् अतिशयेन बाठः, बाठः इति शक्तिशाली इत्यर्थे तस्य प्रयोगः।
पाठः भृशः इत्यर्थः भृशप्रतिज्ञयोर्पाठम् पाठमिति निश्चयार्थेपि वयं वदामः पाठं पाठम् इति वदामः पाठम् इत्युक्ते निश्चयेन इत्यर्थे पाठम् इति शब्दस्य प्रयोगः अस्ति तर्हि पाठ इष्ठ पाठशब्दस्य स्थाने साध इति आदेशः यस्य इति चेति अकारलोपः साधिष्ठ इति रूपं भवति साधिष्ठ द्वयोर्मध्ये अनयोः अतिशयेन पाठः इत्यर्थे साधुशब्दात् साधुशब्दात् यस् साधीयस् साधीयस् तत्र इयसुन् प्रत्ययः भवति चेत् तत्र टिलोपः भवति साथीयन् साथीयस् तत्र प्रथम एकवचने साथीयान् इति साथीयान् साथीयान् एवं नेदिष्ठः नेदीयान् साधिष्ठः साथीयान् इति तत्र रूपाणि अत्र वयं तिष्ठामः इदानीम्।